श्रीवत्सवक्षसे श्रियः कान्ताय कल्याणनिधयेऽधिना लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रमचक्षुषे श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये श्रीनिवासाय मङ्गलम् सर्वावयव सौन्दर्य सम्पदा सर्वचेतसा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् व्याय निरवध्याय सत्यानन्दचिदात्मने स्वरः सर्वविदे सर्वशक्तये सर्वशेषिणे परस्मै ब्रह्मणे पूर्णकामाय परमात्मने आकारतत्त्वमश्रान्तमात्मनामनुपश्यता प्रायस्वचरणौ पुंसां शरण्यत्तेन पाणिना दयामृततरङ्गिन्यास्तरङ्गैरतिशीतलैः श्रग्भूषाम्बरहेतीनां सुषमावहमूर्तये श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणीतटे श्रीमत्सुन्दरजामातृमुनिमानसवासिने नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सद्गुरुदायास्तु मङ्गलम् नीराजनम् समर्पयामि गोविन्द।